चतुर्भुजा जगन्नाथ कण्ठशोभित कौस्तभ पद्मनाभ वेदगर्भ चन्द्रसूर्य विलोचना। जगन्नाथ लोकनाथ नीलद्रिसह परहरि दीनबन्धु दया सिन्धु कृपालोचन रक्षका। कम्बुपाणि चक्रपाणि पद्मनाभ नरोत्तमा जगतं पालक व्यापी सर्वव्यापी सुरेश्वरा। लोकराजा देवराजा चक्रभूपश्च भूपतिः नीलद्रि बद्रीनाथश्च अनन्त पुरुषोत्तमा। तर्कशोधय कल्पतोरु विमल प्रीतिवर्धना बलभद्र वासुदेव माधव मधुसूदना। दैतरी कुण्डरी कक्ष वनमली वरप्रिया ब्रह्म विष्णु तुसमे वंश मुरारी कृष्ण केशवा। श्रीराम सच्चिदानन्द गोविन्द परमेश्वर विष्णुर्विष्णु महाविष्णु प्रभा विष्णु महेश्वरा। लोककर्ता जगन्नाथ माहिकर्ता महायशा महर्षि कपिलाचार्य लोकचारी सुरहरि। आत्मा च जीव महालाश्च सुध संसार पालका एकनेक मम प्रिय ब्रह्मवादि महेश्वरा। द्विभुजश्च चतुर्बाहु शतबाहु सहस्रः पद्मपत्र विशालक्ष्म पद्मगर्भ परहरि। पद्महस्त देवपाल दैतरी दैत्यसना चतुर्मूर्ति चतुर्बाहुश्चतुर्नाना सेवतः। पद्महस्त चक्रपाणि शङ्खहस्त गदाधर महावैकुण्ठ वसिष्ठ लक्ष्मीप्रीतिकर सदा। कथयामि सहस्राणि नमामि तव च मानका कथयामि सहस्राणि नमामि तव च मानका नमामि तव च मानका নমামি তব চ মানকা। ভিডিওটি ভালো লাগলে লাইক করুন, শেয়ার করুন আর সাবস্ক্রাইব করে আমাদের পাশে থাকুন।